नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिकेऽनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्झषि अभ्यासे चर्च खरि च वावसाने अणो प्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटि हलोयमाञ्यमिलोपः झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् लघुसिद्धान्तकौमुद्याः हल् सन्धि प्रकरणे अद्य षष्ठे खण्डे पूर्वसवर्णसन्धिं पश्यामः। एतावता अस्माभिः बहवः हल् सन्धयः अधीताः। झलाञ्जषोन्ते इत्यनेन पदान्ते झल् वर्णानां जष्ट्वं विधीयते। खरि च इत्यनेन खरि परे झलां चर् वर्णः आदेशत्वेन विधीयते। अयमेव चर्त्रसन्धिः इत्युच्यते। श्चुत्वसन्धि विधायकं सूत्रं स्तोः श्चुना श्चुः सकारतवर्गयोः शकार च वर्गाभ्यां योगे शकार च वर्गौ आदेशौ भवतः इति सूत्रार्थः। तत्र तृतीया विभक्तिः उपयुक्ता इत्यतः पूर्वं वा परं वा श्चु अस्ति चेत् स्तोः श्चुत्वं भवति। तत्र निषेधः विद्यते। शात् परस्य तवर्गस्य चुत्वं न भवति इति निषेधः। ष्टुत्वविधायकं सूत्रं तु ष्टुनाष्टुः इति स्तोः इति अनुवर्तते। सकारतवर्गयोः षकारटवर्गाभ्यां योगे षकारटवर्गौ आदेशौ भवतः। तत्र निषेधद्वयं विद्यते। न पदान्तात् टोः पदान्ते विद्यमानात् टवर्गात् परस्य स्तोः ष्टुत्वं न भवति। षट् सन्तः षट्ते इत्यादिषु। एवमेव तोः षि तवर्गस्य षकारे परे ष्टुत्वं न भवति। ततः अनुनासिकसन्धिः दृष्टः। यरोनुनासिकेऽनुनासिको वा इति सूत्रं पदान्तस्य यरः अनुनासिके परे अनुनासिकः। अत्र विशिष्य वर्गपञ्चमः आदेशः भवति। विकल्पेन आदेशः भवति। प्रत्यये भाषायां नित्यम् इत्यनेन तु प्रत्यये अनुनासिके प्रत्ययस्य यः श्रूयमाणः अनुनासिकवर्णः तत्र कैश्चित् पृष्टमासीत्। बहुषु प्रत्ययेषु णुवुल् णमुल् इत्यादिषु आदौ अनुनासिकवर्णः उपदेशे भवति, किन्तु तस्य इत्संज्ञा भवति, लोपश्च भवति, प्रत्यये न श्रूयते। अतः तादृशेषु अनुनासिकसन्धेः प्रसक्तिः नास्ति। यत्र प्रत्ययस्य आदौ अनुनासिकवर्णः श्रूयते तत्र अनुनासिकसन्धिः नित्यं भवति इति वार्तिकेन उच्यते। प्रत्यये भाषायां लौकिकप्रयोगे नित्यं भवति इति। तत्र विशिष्य यथा मया उक्तं मयट् इति प्रत्ययः एवं मात्रच् इति प्रत्ययः, एतयोरेव प्रसक्तिः। मतुप् प्रत्ययस्य विषये कैश्चित् पृष्टं। गतवर्गेपि उक्तं, गणेपि उक्तं, पुनः वदामि। मतुप् प्रत्ययस्य विषये अनुनासिकसन्धेः प्रसक्तिः प्रायेण न भवति।
यतोहि सामान्यतः मतुप्रत्ययस्य मकारस्य स्थाने वकारः आदेशः भवति पूर्वं एते वर्गीयव्यञ्जनानि सन्ति चेत्। कानिचन पदानि सन्ति गरुत्मान् इत्यादि यत्र मकारस्य वकारादेशः न भवति किन्तु तत्र पदसंज्ञा अपि नास्ति। तत्र तसौमत्वर्थे इति विशिष्टं सूत्रमस्ति येन पदसंज्ञां बाधित्वा तत्र भसंज्ञा विधीयते। पदान्तत्वं नास्ति इत्यतः तत्रापि प्रसक्तिः न भवति। अतः यावत् मया दृष्टं एतत् प्रत्ययद्वयमेव मयट् एवं मात्रच् इति प्रत्ययद्वयं भवति यत्र अनुनासिकसन्धेः नित्यम् अनुनासिकसन्धेः प्रसक्तिः भवति। ततः परसवर्णसन्धेः एकं सूत्रं दृष्टं तोर्लि इति तवर्गस्य लकारे परे परसवर्णः। अत्र परवर्णः लकारः तस्य सवर्णः इत्युक्ते केवललकारः अथवा अनुनासिकलकारः भवति। तथ दध एते वर्णाः सन्ति चेत् तत्र लकारः भवति केवललकारः। नकारः अस्ति चेत् तस्य स्थाने अनुनासिकलकारः आदेशः भवति। अतः उदाहरणानि दृष्टानि। तद् लयः तल्लयः विद्वान् लिखति विद्वान् लिखति इत्यत्र अनुनासिकलकारः भवति। इदमेकमेव सूत्रं न, अग्रे अपि परसवर्णसन्धिः अस्ति। वस्तुतः अनुस्वारस्य इ परसवर्णः वा पदान्तस्य इति सूत्रद्वयम् अस्ति। अनुस्वारसन्धिं दृष्ट्वा अनन्तरम् अनुस्वारस्य परसवर्णं वयं पश्यामः। इदानीं तोर्लि इति एकं सूत्रम् अधीतमस्ति। अनेन इदमेकमेव सूत्रं न परसवर्णसन्धेः, अग्रे वयं पश्यामः। अद्य पूर्वसवर्णसन्धिं प्रविशामः। सूत्रमस्ति उदस्थास्तम्भोः पूर्वस्य इति। क्रमं पश्यामः चेत् अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि इति त्रीणि सूत्राणि परसवर्णं बोधयन्ति। ततः उदः स्थास्तम्भोः पूर्वस्य सवर्णः पूर्वसवर्णः पूर्वसवर्णः इति पूर्णं सूत्रे नास्ति, पूर्वस्य सवर्णः इति अनुवर्तते। अतः पूर्वसवर्णः भवति इत्यर्थः सिद्ध्यति। उदः इति पञ्चमी, स्थास्तम्भोः इति षष्ठी, पूर्वस्य इति षष्ठी, किन्तु पूर्वस्य सवर्णः इत्यत्र अन्वयः, अतः आहत्य पूर्वसवर्णः इति अत्र विधेयः आदेशः भवति। उदः परयोः स्थास्तम्भोः पूर्वसवर्णः इति सूत्रार्थः स्पष्टः। उद् इत्यस्ति वयं जानीमः प्रादयः उपसर्गाः ये दृष्टाः उपसर्गाः क्रियायोगे इति, तत्र प्रादिगणः यः अस्ति तत्र उद् इत्यपि निपातः पठ्यते। प्रपरा अपसम् अनु अव निस् निर् दुस् दुर् वि आङ् नि अधि अपि अति सु उत् अभि प्रति परि उप एते प्रादयः इति, तत्र उद् इति निपातः अस्ति। स्थास्तम्भोः इति षष्ठी द्विवचनं धातुद्वयम् अत्र निर्दिश्यते। स्था इति तु ष्ठा गतिनिवृत्तौ इति धातुः, औपदेशिकः धातुः। तिष्ठति इत्यस्य मूलधातुः भवति ष्ठा इति, तस्यैव स्था इति रूपं सिद्ध्यति। तत्र मूलरूपे ष्ठा इत्यस्ति, षकारस्य सकारः ठकारस्य थकारः, अतः तत्र स्था इति भवति। स्तम्भ इत्यत्र तु धातुद्वयम् अस्ति, उभयं स्वीकर्तुं शक्यते। ष्टभि प्रतिबन्धे इति धातुः अस्ति, अपि च स्तम्भु रोधने स्तम्भने च इत्यपि
सौत्रः धातुः अस्ति, उभयोः स्वीकारः कर्तुं शक्यते। एवं च स्था इति एकः धातुः, स्तम्भ इति एकः धातुः, उद् इति उपसर्गः, स्था स्तम्भ एतौ धातु भवतः। धातुः इत्युक्ते केवलः धातुः इति न भवति, अपि तु धातोः रूपं तिङन्तरूपं भवति अथवा कृदन्तरूपं भवति। अत्र स्था स्तम्भ इति तु कृदन्तरूपं भवति। स्थानं, स्तम्भनं, स्थितिः इत्यादि रूपाणि भवन्ति। पूर्वस्य सवर्णः, अत्र पूर्वः नाम तकारः भवति, तस्य सवर्णः इति स्वीकरणीयः। अग्रे वयं पश्यामः। तत्र स्था स्तम्भोः इति षष्ठी, एतयोः स्थाने कदा अत्र उत् इति प्रदर्शितम्। अग्रे अहं प्रक्रियां दर्शयामि। वस्तुतः मूलरूपम् उद् इति भवति। उद् स्था इति स्थिते आदौ खरिच इत्यनेन चर्त्वं भवति, अतः उत् इति भवति। उद् खरिच इति चर्त्वे कृते उत् इति भवति। उभयं समानं। I mean, this is not different from उद्. उद् इत्यत्रैव दकारस्य स्थाने तकारः आदेशः क्रियते इत्येतावदेव। अतः तत्र भ्रमस्य आवश्यकता नास्ति। पूर्णं प्रक्रियां वयं यदा अन्ते पश्यामः तदा क्रमः कथम् इति ज्ञायते। अनयोः स्थाने पूर्वसवर्णः, तत्र तवर्गस्य सर्वे वर्णाः सवर्णाः भवन्ति। तत्र वस्तुतः अत्र परिभाषाद्वयम् उपयुज्यते अस्मिन् सूत्रे। परिभाषाद्वयमपि अस्माभिः पूर्वमेव अधीतमस्ति। इदानीं लघुकौमुद्याम् अस्मिन् प्रसङ्गे स्वीक्रियते। प्रथमं तु पञ्चमी अस्ति अत्र उदः इति, अतः तस्मादित्युत्तरस्य पञ्चमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इति पञ्चमी निमित्तत्वेन अत्रैव स्वीकृतमस्ति। अतः अत्रैव परिभाषा उच्यते। अतः उदः परयोः स्थास्तम्भोः इत्यर्थः भवति। अपि च अपरा अपि परिभाषा अस्माभिः दृष्टा, आदेः परस्य इति। कुत्र इति स्मारणीयं चेत् आदेशस्थाननिर्णयः इत्यस्मिन् खण्डे चतस्रः परिभाषाः अस्माभिः अधीताः। अलोन्त्यस्य, ङिच्च, आदेः परस्य, अनेकाल्शित् सर्वस्य इति। तत्र परस्य यद्विहितं तत् तस्य आदेः बोध्यम् इति परिभाषया उच्यते। अतः उदः परयोः स्थास्तम्भोः पूर्वसवर्णः इत्युक्ते कस्य भवति? स्था इत्यस्य सम्पूर्णस्य भवति वा, स्तम्भ इत्यस्य सम्पूर्णस्य भवति वा इति चेत् न। आदेः, आदौ यः वर्णः नाम सकारः, स्था इत्यत्र यः सकारः, स्तम्भ इत्यत्र यः सकारः, तस्य सकारस्य स्थाने पूर्वसवर्णः आदेशः भवति इति सूत्रार्थः। अत्र परिभाषाद्वयं, तस्मादित्युत्तरस्य एवञ्च आदेः परस्य इति उभयोः परिभाषयोः उपयोगः क्रियते। इदानीं पूर्वसवर्णः इत्युक्ते पूर्वं यः तकारः दकारः वा, तस्य सवर्णः इत्युक्ते पञ्चवर्णाः सन्ति। त थ द ध न। तत्र परसवर्णे तोर्लि इत्यत्र सवर्णद्वयमेव आसीत्, लकारः अनुनासिकलकारः। पूर्वं विद्यमानः स्थानी अननुनासिकः चेत् अननुनासिकः लकारः, अनुनासिकः चेत् अनुनासिकः लकारः इति अस्माभिः निर्णयः कृतः आन्तरतम्यम् आश्रित्य। अत्र तु स्थानी सकारः अस्ति, पञ्च सवर्णाः सन्ति। एतेषु कः आदेशः भवति इति प्रश्नः उदेति। सकारस्य, स्थानी कः अस्ति? सकारः। आदेः इत्युक्तत्वात् सकारः अस्ति चेत् तस्य आदेशः भवति। कः तस्य पूर्वसवर्णः भवति इति प्रश्नः।
सकारस्य अन्तरतमः सदृशतमः पूर्वसवर्णः एतेषु पञ्चसु कः भवति इति प्रश्नः भवति। तत्र स्थाने अन्तरतमः इति द्रष्टव्यं। तत्र स्थानी अस्ति सकारः, आदेशाः इत्युक्ते सवर्णाः पञ्च सन्ति। तत्र आदौ वयम् उच्चारणस्थानं पश्यामः चेत् लितुलसानां दन्ताः। बहोः कालात् पूर्वं कृतं, किन्तु स्मरन्ति इति विश्वसिमि। वर्णोत्पत्तिस्थानानि तत्र लितुलसानां दन्ताः, सकारस्य स्थानं दन्ताः, तु तवर्गस्य स्थानम् अपि दन्ताः एव। नकारस्य दन्तैः सह नासिका अपि अस्ति, किन्तु त थ द ध चतुर्णामपि दन्ताः एव स्थानम्। अतः स्थानसाम्यम् आश्रित्य निर्णयः कर्तुं न शक्यते। पूर्वं कृतं किल, यथा जष्ट्वं करणीयं। मूर्धन्य षकारस्य अन्तरतमः जश्वर्णः कः इति चेत् मूर्धन्यः डकारः इति स्थानसाम्यम् आश्रित्य अस्माभिः निर्णयः कृतः, किन्तु अत्र कर्तुं न शक्नुमः, यतोहि समानम् अस्ति। त थ द ध सर्वेषामपि दन्ताः एव स्थानम्, अतः आन्तरतम्यनिर्णयः कर्तुं न शक्यते। आभ्यन्तरप्रयत्नं पश्यामः चेत् सकारस्य ईषद्विवृतः, ईषद्विवृतम् ऊष्मणाम्, ऊष्मवर्णः तस्य ईषद्विवृतः प्रयत्नः। एते सर्वे तु स्पृष्टाः, त थ द ध न कादयो मावसानाः स्पर्शाः, अतः सर्वथा तत्र साम्यं नास्ति। तर्हि किं करणीयं? बाह्यप्रयत्नाः द्रष्टव्याः। तत्रापि प्रश्नः आसीत्, किमर्थं, कुत्र उपयोगः क्रियते बाह्यप्रयत्नानाम् इति। एतादृशस्थलेषु आन्तरतम्यनिर्णयं कर्तुम् अस्माभिः बाह्यप्रयत्नानाम् उपयोगः क्रियते। इदानीं सकारस्य के बाह्यप्रयत्नाः, केऽपि स्मरन्ति वा? सकारस्य स्थानी अस्ति सकारः, सकारस्य बाह्यप्रयत्नाः के के भवन्ति? रूपसुधा भगिनी। नमस्ते भगिनी। वदतु। सकारस्य बाह्यप्रयत्न विवार श्वास अघोषः। विवारः श्वासः अघोषः महाप्राणः। एवं च चत्वारः बाह्यप्रयत्नाः तत्र सन्ति। विवारः श्वासः अघोषः, खरः विवाराः श्वासाः अघोषाश्च। विवारः श्वासः अघोषः महाप्राणः इति चत्वारः बाह्यप्रयत्नाः भवन्ति। इदानीम् एतेषु तकारस्य के के बाह्यप्रयत्नाः भवन्ति? तकारस्य विवारः श्वासः अघोषः अल्पप्राणः तकारः, थकारस्य विवारः श्वासः अघोषः महाप्राणः, दकारस्य द ध न सर्वेषामपि संवारनादघोषाः अल्पप्राण महाप्राणभेदः अस्ति। एवं च यः स्थानी तस्य अन्तरतमः आदेशः भवति थकारः। So it is only thakara which has completely matching bahya prayatnas with sakara. So vivara shvasa aghosha mahaprana rupam bahya prayatna samyam ashritya sakarasya sthane thakarah adeshah bhavati iti nirnayah kartum shakyate. So the closest to sakara among the Vargiya Vyanjanas is the second letter because it has the same Bahya Prayatnas. Tarhi idanim ut sthanam ityasti. Tatra takarasya ud ityasmat parasya sthadhatoho sakarasya sthane purva savarnaha thakaraha adeshah kriyate.
उत् थ स्थानम् उदः परस्य स्थाधातोः सकारस्य स्थाने पूर्वसवर्णः इत्युक्ते थकारः आदेशः भवति उत्थानम् इति रूपं भवति. This is not yet the final form. अग्रे किञ्चित् भवति, किन्तु इदानीम् अत्र परिभाषाद्वयं लघुसिद्धान्तकौमुदीक्रमे इदानीं दीयते, अतः स्मरणार्थं पठामः. तस्मादित्युत्तरस्य पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम्. कः अर्थः सर्वैः ज्ञातमेव. यत्र सूत्रे पञ्चमी विभक्तिः उपयुज्यते तदा कार्यं कस्य भवति? यः तस्मात् निमित्तात् वर्णान्तरेण अव्यवहितः. अव्यवहितः परः. परः is that which is after. Avyavahita paraha means which is immediately after. Say if you have ud, you have something in between and then have the stha dhatu, then you will not get the sandhi. So ud should be immediately followed by stha. That is what it means, stha or stambh. So varnantarena avyavahitasya. So the karya, the sthani and the nimitta should not be separated by any letter. They should be immediately next to each other, and the sthani should be after the adesha. Sayeva arthaha paribhashayaha bahutra asmabhihi upayukta. Adeh parasya iti apara paribhasha. Parasya yad vihitam तत्तस्य आदेः बोध्यम्. यत्र परस्य कार्यम् उच्यते, यथा अत्र उदः परयोः स्थास्तम्भोः सवर्णः इत्युक्ते आदेः प्रथमवर्णस्य आदेशः भवति इति सस्यथः. स्थास्तम्भ इत्येतयोः सकारस्य स्थाने थकारः आदेशः भवति. इदानीम् अग्रे अन्यदेकं सूत्रं प्रवर्तते, झरोझरि सवर्णे इति. तत्र अत्रैव त्रिपाद्यां चतुर्थपादे एव अग्रे अस्ति झरोझरि सवर्णे. हलोयमां यमिलोपः इति सूत्रात् हलः इति अनुवर्तते, लोपः इति अनुवर्तते. झयोः इत्यतः अन्यतरस्याम् इति अनुवर्तते. हलः इति पंचमी, झरः इति षष्ठी, सवर्णे झरि इति सप्तमी. So हल, झर and सवर्ण झर. तदा किं भवति? लोपः भवति इति अनुवर्तते. अन्यतरस्याम् इति पदम् अत्र अस्ति. तद्वस्तुतः सप्तमी विभक्ति एकवचनं, किन्तु अत्र व्याकरणे अन्यतरस्याम् इत्यस्य वा इत्यर्थः. पाणिनीय व्याकरणे त्रयः शब्दाः उपयुज्यन्ते. वा, विभाषा, अन्यतरस्याम् इति. त्रयमपि समानार्थकम्, ऑप्शनली इत्यर्थः. एवं च हलः परस्य झरः वा लोपः सवर्णे झरि इति सूत्रार्थः. हल इति सर्वाणि व्यञ्जनानि. झर झभञ् घडदश् जवगडदश् खफछठथ जटतौ कपै शशसर् हल. सर्वेषां वर्गाणां प्रथम द्वितीय तृतीय चतुर्थ वर्णाः श श स एते सर्वे वर्णाः झर वर्णाः इत्युच्यन्ते. सवर्णे झरि इति निमित्तम्. So when the jhar is followed by a savarna jhar, तत्र पश्यामः चेत् झर वर्णस्य हलः परस्य झर वर्णस्य सवर्णे झरि परे विकल्पेन लोपः भवति इत्यर्थः. तत्र इदानीम् अस्माभिः किं कृतम्? उत् स्थानम् इत्यत्र सकारस्य स्थाने थकारादेशः कृतः. उत् थ स्थानम् इत्यस्ति. इदानीम्
अग्रे पश्यामः चेत् तत्र उत् इति तकारः हल् वर्णः, ततः विद्यमानः थकारः झर् वर्णः, अग्रे अपरः थकारः अस्ति, सः सवर्णः झर् वर्णः। हलः परस्य झरः सवर्णे झरि परे विकल्पेन लोपः भवति, अतः उत्थानम् इति रूपम्। तकारात् परस्य प्रथमथकारस्य विकल्पेन लोपः भवति, लोपे कृते उत्थानम् इति रूपम्। एकः तकारः एकः थकारः, लोपः विकल्पेन भवति, न क्रियते चेत् तत्र थकारद्वयं श्रूयते। उत्थानम् इत्यत्र उच्चारणे भेदः प्रायेण न ज्ञायते, किन्तु थियोरेटिकली रूपे तु तकारः थकारः थकारः इति त्रयः वर्णाः भवन्ति। तत्र महाप्राणस्य आधिक्यं भवति, थकारद्वयम् अस्ति इत्यतः। इदानीं वस्तुतः खरिच इति सूत्रम् अस्मिन् प्रसङ्गे लघुसिद्धान्तकौमुद्याम् उच्यते। एतावता तु न उक्तं। खरी झलां चरः स्युः इति उदः दस्य तः। उद् इत्यत्र यः दकारः अस्ति तस्य खरिच इत्यनेन चर्त्वं भवति इति अस्मिन् प्रसङ्गे एव चर्त्वसन्धिं बोधयति, किन्तु यथा अस्माभिः दृष्टं पूर्वमपि बहुत्र खरिच इत्यस्य प्रसक्तिः अस्ति। इदानीं वयं पूर्णां प्रक्रियां पश्यामः चेत् उद् स्थानम् इत्यस्ति। आदौ झलां जशोन्ते इति तु अस्त्येव, यतोहि उपसर्गाणामपि पदसंज्ञा भवति। उपसर्गाणि अव्ययानि भवन्ति, उपसर्गाः अव्ययानि भवन्ति। तत्र पदं भवति झलां जशोन्ते, भेदः न ज्ञायते. So it's always there, but we don't see because the dakara is there. Tataha kharicha ityanena chartve krite ut sthanam iti bhavati. Idanim udasthastambhoh purvasya ityanena sakarasya sthane thakaradeshah purvasavarnah kriyate ut th thanam iti bhavati. Idanim झरोझरि सवर्णे इति पाक्षिकः वैकल्पिकः लोपः उत् थानं, प्रथमथकारस्य लोपः भवति, अतः रूपद्वयं भवति। उत्थानम् उत्थानम् इति रूपद्वयं भवति। इदं स्मर्तव्यं सर्वदा त्रिपाद्यां सूत्रसङ्ख्याक्रमेण एव प्रवृत्तिः करणीयः। So 8, 2, 39, 8, 4, 55, 61, 65. So anenaiva kramena pravrittihi bhavati sutranam. Okay. Why is it the first thakara? I mean, I don't understand the question. What difference does it make since both are thakara? In the first form, there is one takara and one thakara. In the second form, there is one takara and two thakaras. That is the difference between the two forms. Will anachicha apply here after this? After this, you cannot do it because anachicha is 8-4-48. It comes before this. Okay. So you cannot do that here after doing all this. Okay. And अन्यः एकः प्रश्नः अस्ति. While Panini is using 3 different words for optional, is there any difference between the 3 words technically? As I said, va vibhasha anyatarasyam iti padatrayam Paninina upayuktam. Tatra paryayavachaneshu laghava gaurava charcha nadriyate iti paramparika matam. So according to our tradition, there is no difference. So they are all the same. Kopi bhedaha nasti sampradayanugunam.
केचन पाश्चात्याः विद्वांसः तत्र अध्ययनं कृत्वा, there is a very famous paper by Paul Kiparsky Mahodaya. He has done some study of the language, and he tries to show that there is a difference when Panini says va, vibhasha and anyatarasyam. But according to the Bharatiya Vyakhyana Parampara, there is no difference. It is just everything is optional and both forms are equally valid. Okay. So we will move ahead and see the another example, stambha dhatuhu, right? So stha dhatoho udaharanam drishtam ud sthanam ityatra ud stambhanam. Stambhana is to hold or to freeze or to stop something. So ud stambhanam ityatra अत्रापि समानः क्रमः आदौ जष्ट्वं भवति ततः चर्त्वं भवति उत् स्तम्भनं ततः उदस्थास्तम्भो पूर्वस्य इत्यनेन प्रथमस्य सकारस्य थकारादेशः भवति उत् थ स्तम्भनम् अत्र मध्ये महाप्राणः पूर्वं परम् उभयत्र अल्पप्राणः अस्ति अत्रापि झरोझरि सवर्णे इति भवति यतोहि हलः परस्य झरः वा लोपः सवर्णे झरि थकारस्य तकारः सवर्ण एव अतः अत्रापि लोपः भवति चेत् उत्तम्भनम् इति रूपं भवति अत्र महाप्राणवर्णः नास्ति उत्तम्भनं न उत्तम्भनं पूर्वत्र उत्थानम् एकः अल्पप्राणः अपरः महाप्राणः अत्र तु उत्तम्भनम् इति रूपं यत्र तु लोपः न भवति तत्र उत्तम्भनम् इत्येव रूपम् अत्र उच्चारणे भेदः ज्ञायते त थ त उत्तम्भनम् इति वर्णत्रयम् अत्र श्रूयते यदा लोपः न भवति लोपः भवति चेत् महाप्राणस्य श्रवणं न भवति उत्तम्भनम् इति रूपं भवति अत्रापि सूत्रक्रमः तथैव भवेत् इति स्मर्तव्यम् अत्र कश्चित् विशेषः उभयत्रापि यत्र उत्थानम् इत्यत्र अथवा उत्तम्भनम् इत्यत्र चर्त्वं भवति वा इति अर्थात् उत्थानं वयं सामान्यतः पश्यामः भाषायां महाप्राणद्वयं प्रायेण न भवति यत्र यत्र महाप्राणद्वयं भवति तत्र प्रथमवर्णस्य अल्पप्राणत्वं भवति जष्ट्वं भवति अथवा चर्त्वं भवति सामान्यतः महाप्राणद्वयस्य एतादृशेषु वर्गीयव्यञ्जनेषु विशिष्य महाप्राणद्वयस्य श्रवणं न भवति अत्र तु एवमस्ति एवं च बहूनाम् अत्र सन्देहः अपि भवति उत्थानम् इत्यत्र तकारद्वयं विलिख्य एकं थकारं लिखन्ति बहवः तर्हि किं साधु तत्र यः थकारः अस्ति तस्य खरि च इत्यनेन चर्त्वं कर्तुं शक्यते वा खरि परे झलां चर् भवति अतः द्वितीयथकारे परे प्रथमथकारस्य तकारं कृत्वा उत्थानम् इति कर्तुं शक्यते वा इति प्रश्नः यथा प्रातः सूर्योदयात् प्राग् उत्थानं स्वास्थ्यकरम् इत्युक्ते यत्र लोपः नास्ति लोपः भवति चेत् एकः तकारः अपरः थकारः तत्र सन्देहः नास्ति अत्र थकारस्य चर्त्वं भवति वा इति प्रश्नः उत्तरं तु प्रायः ज्ञातमेव स्यात् अत्र प्रथमथकारस्य प्राप्तिः कथं भवति इति चेत् उदस्थास्तम्भोः पूर्वस्य इत्यनेन सकारस्य स्थाने थकारादेशः भवति इदानीं चर्त्वं वयं कर्तुं प्रयत्नं कुर्मः चेत् चर्त्वविधायकं सूत्रमस्ति खरि च
if you want to convert this thakara to takara, we have to use the sutra kharicha. But kharicha is placed before udasthastambho purvasya. It is 8455. So kharicha does not recognize this thakara at all. It only sees the sakara. And if you apply kharicha to sakara, the sakara will be replaced by sakara itself. There is no change. So after you convert the sakara to thakara, you cannot apply kharicha because udasthastambho purvasya is asiddha to kharicha. So chartva drishtya thakaradeshah asiddha, and therefore the thakara will remain a thakara. You cannot make this double takara. Okay, ataha atra chartvam na bhavati, thakaradvayam eva sadhu rupam bhavati. Okay. एतावता अद्य वयं पूर्वसवर्णसन्धिं दृष्टवन्तः उदस्थास्तम्भोः पूर्वस्य इति तत्रैव झरोझरि सवर्णे इत्यपि लोपः अपि दृष्टः. The lopa is not recognized as a separate sandhi by itself, as in we don't have a name for it, but it is still there and it is there in the same prakarana. Okay, so झरः लोपः झरोझरि सवर्णे इत्यनेन विकल्पेन लोपः भवति. Okay. प्रश्नाः? There is no savarna. How come lopa happens? I assume this is about uttambhanam. There is savarna, right? So ut th tambhanam. So there is hal, halapparasya jharaha valopaha savarne jhari. Thakarasya takaraha savarnaha. वर्गे वर्गीय व्यंजनेषु वर्गस्य सर्वेपि वर्णाः परस्परं सवर्णाः भवन्ति. अतः थकारस्य तकारः सवर्ण एव, तस्य विकल्पेन लोपः भवति. उत्तम्भनम् इति रूपं भवति. उत्तम्भनम् इत्यस्य कः अर्थः इति केनचित् पृच्छ्यते. द्रष्टव्यम्. उत्थानम् उत्तम्भनम्. I don't know the exact meaning because upasargena dhatvarthaha balad anyatra niyate. Stambhanam iti to stop or to hold or to control ityarthaha asti. Uttambhanam ud iti upasargasya prayena upari urdhvam ityadi arthaha bhavanti. Ataha urdhvam svikritya tatra stambhanam ityadi arthaha bhavitum arhanti. Kintu prayogaha drashtavyaha. अस्तु, अन्ये केऽपि प्रश्नाः सन्ति वा? उत्थानम् इत्यत्र तु उत्तिष्ठति प्रसिद्धः अर्थः, तत् ज्ञायते. गेटिंग अप, रेसिंग अप इत्यर्थः. उत्तम्भनं टु अपहोल्ड भवितुमर्हति. So you lift something and you hold it there. That is uttambhanam. Okay. Any other questions? Or we can stop. I think we have finished early, but it's okay. I think the next one will take time. If we start, we will not be able to finish. अतः अद्य अत्र भवतु. अग्रिमवर्गे अग्रे पश्यामः. प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति. Yes, Sudha Bhagini. Mahoday, this Utthanam, then you have said in the last slide that this Utthanam ityeva sadhu,
with the double th, but the first th had gone because of jharo jhari savarne. So going by that, ut plus thanam also is sadhu, no? That form is also sadhu, right? I meant among these two. So there is one option with one takara, two thakaras, and two takaras and one Oh, thakara. single. Okay, okay. So this is wrong. Of course, the two forms are correct. One with double thakara and one with single thakara. Single and double. A single alpa prana mahaprana tha and Yeah. alpa prana mahaprana Is mahaprana. correct. Yes. Alpa prana mahaprana is correct. Alpa prana mahaprana is not correct. Dhanyawad. So there is a request, I think, with this one. I'll just explain again what is the question here. The question here is, when there is no lopa, this is, we are not talking about the lopa. When there is lopa, there is one takara and one thakara, which is fine. The question is when there is double thakara. So what we have, the configuration is th plus th plus th. Now the question is, can I convert this thakara to takara by kharicha? Kharicha says khari pare, khari thakare pare, jhalam charahasyuhu. So the first letter, the th, is replaced by th. Then we would have th, and th. So can I do this? Because khari pare jhalam char bhavati, you have khar parakatva. Can I convert this thakara to takara? The answer is we cannot do it because this thakara itself is not known. Kharicha comes before udastha stambho purvasya. So it sees only the sakara. It does not even recognize the thakara. And therefore the first thakara cannot be converted to takara. That is the answer. It's a very, very simple and direct application of asiddhatva, purvatra siddham. Tripadyam purvam prati param shastram asiddham syat. Yes, Bhanumati. Bhagini, you have a question? Yeah, Bhagini, in Utthanam, there are two it. My question was, why should we, by that lopa, why only the first tha should be deleted and not the second tha? That was my question. I'm not talking about the condition for the lopa is halah parasya jharaha savarne jhari pare. The second thakara does not have a savarna jhar following it. You need that hal jhar and savarna jhar. Now, if you want to delete this tha, we do have a hal before it, but we don't have a savarna jhar after it. There is akara. There is no jhar. Oh, okay. So that you was cannot my question. delete this thakara. That was my doubt. Thank you. Yeah. So this sutra is only for two dhatus. Yes, stha and stambha. You can have different forms. I mean, sthanam is there. You can have sthitihi, etc. Okay. There is a question which is not directly related to it. Why is Vriddhiradich not getting the Jashtvam for the ending chakara? You can do a Jashtva and then you can do Vavasane Chartva. At the end, Vavasane Chartvam Sarvatra Bhavatyeva. You can say Vriddhiradich. Actually, when you say recite the sutras in Samhita, that is when we tell along with the next sutra, Vriddhiradai Jadeng Gunaha, there will be Jakara which is heard, not Chakara. So there will be Jashtva. When you give the only the sutra, because it is Avasana, we will have Vavasane iti Chartvam Bhavati. Okay. There is one more question. Uttishtha Govinda ityatra. See, in Uttishta, we don't even have the sakara. It is just the stha dhatu, the form is tishtha. So you have
ud plus tishtha, which becomes ut tishtha. There is no sakara. There is no application of this sutra at all. Only when you are hearing that sakara in that stha and stambha, like forms like sthanam, sthitihi, etc. There only you have this sutra. Okay. Here, I mean, even assuming you say this is tha dhatu and do it, the takara will get takara. There is no change at all. No change will happen. It is only when there is sakara, it is converted to thakara. Okay. So I think we will stop here. येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. धन्यवादः.